रेकॉर्डिंग करूँ। ओम सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। एतावता अस्माभिः जष्ट्वसन्धि, चर्त्वसन्धि, श्चुत्वसन्धि तस्य अपवादात्मकसूत्राणि, ष्टुत्वसन्धि तस्य अपवादात्मकानि सूत्राणि पठितानि। ततः अनुनासिकः इति अपि एकः अपरः प्रकारः दृष्टः। तथा लत्वं तोर्लि इति सूत्रेण तत्र लत्वं क्रियते। तत्रैव एकं वार्तिकम् अपि पठितं। नस्य वार्तिकं न विशेषतः उच्यते नस्यानुनासिको लः इति। अनुनासिकः लकारः भवति कुत्र? नकारस्य स्थाने। तवर्गः इति तोः लि इति कथनेन तवर्गस्य स्थाने लकारे परे सति तादृक् आदेशः भवेत् इति उक्तं। किन्तु तवर्गस्थ नकारे यदि आगच्छति चेत् अनुनासिकः लः इति विशेषत्वेन उक्तम्। अस्तु, अधुना अग्रिमः सन्धिप्रकारः यः वर्तते तस्मिन् विषये पश्यामः। अहं स्लैड् शेर् करोमि। दृश्यते खलु? अग्रिमः पुनः पूर्वसवर्णः इति प्रकारः वर्तते। तस्य प्रथममेव सूत्रमस्ति उदस्थास्तंभो पूर्वस्य इति सूत्रम्। उदस्थास्तंभो पूर्वस्य सः एव क्रमः खलु? तोर्लि तस्य अनन्तरम् इदं सूत्रं वर्तते। अस्य को अर्थः इति चेत् उदः अरयोः स्था स्तंभोः किं भवति? पूर्वसवर्णः भवति इति अर्थः। अधुना पुनः पश्यन्तु, अयम् अधिकारः सर्वत्र अयमेव अधिकारः प्रवर्तते पूर्वत्र सिद्धम् इति। यतो हि अष्टमाध्यायस्य चतुर्थपादस्य सर्वाणि सूत्राणि अत्र वर्तन्ते। त्रिपाद्यां कंटिन्यू भवति। संहितायाम् इति अपि अपरः अधिकारः वर्तते। उभयत्र इदं सूत्रम् आगच्छति अनुनासिकस्य यै परसवर्णः इत्यस्मात् सूत्रात् तत्र सवर्णः इति पदम् अनुवर्तते। अनुस्वारस्य यै पर सः अपि प्रकारः अस्माभिः पठ्यते, अग्रे पठिष्यते। सवर्णः इति पदम् अस्मिन् सूत्रे आगच्छति। तेन उदः स्थास्तंभोः पूर्वसवर्णः इति अर्थः लभ्यते। पूर्वसवर्ण इति तस्य अर्थः भविष्यति। अस्तु, अनेन क्रमेण अनुवृत्ति आगता। अनुस्वारस्य यै परसवर्ण इत्यस्मात् सवर्ण इति पदम् अनुवर्तते। तावदेव अत्र विशिष्टम्। अन्यत् तु सर्वं सूत्रे एव अस्ति। उदः स्थास्तंभोः पूर्वस्य अत्र विसर्गः स्यात्। उदः स्थास्तंभो पूर्वस्य। अधुना तत्र उद् इति शब्दस्य को अर्थः इति प्रश्नश्चेत् भवन्तः प्रादिगणं स्मरन्ति एव। उपसर्गान् के स्मरन्ति? प्र, परा, कोऽपि स्मरति वा? प्र, परा, अप, सम, निर्निस, दुर्दुस. This will be up, I think. Sorry, ut. उत् इति उपसर्ग खलु? चेत् तस्य उपसर्ग इति अपि संज्ञा भवति। कदा भवति तस्य उपसर्ग संज्ञा? क्रियायोगे। उपसर्गाः क्रियायोगे। ते सर्वेपि उपसर्गाः भवन्ति कदा? यदा तेषां
संयोगः क्रियया सह वर्तते। तत्र एकम् अपरं सूत्रम् अस्माभिः पठितं, येन सूत्रेण तेषां निपात इति अपि संज्ञा भवति। स्मरन्ति वा? निपातसंज्ञा केन भवति? गतप्रकरणे एव पठितम्, अन्ते अन्ते आसीत्। प्रादिगणः इति उच्यते खलु। सूत्रं बहु लघु आसीत्, प्रादयः इति सूत्रं। तेन तेषां सर्वेषां निपातसंज्ञा अपि भवति। अस्तु, उद इति शब्देन किं गृह्यते इति चेत् प्रादिगणस्थः उद इति शब्दः वर्तते, तस्य निपात अपि संज्ञा वर्तते। अस्तु, चेत् किम् उच्यते? ततः उद इति शब्दात् यदि स्था तथा स्तम्भः इति यदि धातुः अथवा शब्दः अग्रे वर्तते, एतैः निर्मितः शब्दः। स्था इति धातुः भवन्तः जानन्ति एव, गतिनिवृत्तौ, यत्र गति एव न भवति, नाम किं? यः तिष्ठति, स्था तिष्ठति इत्यस्मिन् अर्थे भवति खलु। स्तब्ध होना, गतिनिवृत्ति होना मतलब क्या? स्तब्ध होना। ठीक है, तस्मिन् अर्थे अयं स्था इति धातु वर्तते। स्तंभ इत्यस्य कृते धातुद्वयं, ष्टम्भि प्रतिबन्धे, स्तम्भु रोधने स्तम्भने च इति तस्य अर्थद्वयं। तेभ्यः धातुभ्यः ल्युट् प्रत्ययः यदि क्रियते चेत् स्थानं, स्तम्भनम् इत्यादीनि रूपाणि तत्र भवन्ति। स्थानं तथा स्तम्भनं। ष्ठा धातोः ल्युट् प्रत्ययः क्रियते चेत् स्थानमिति रूपं लभ्यते। ष्टम्भि अथवा स्तम्भु इत्यस्मात् शब्दात् यदि ल्युट् प्रत्ययः क्रियते चेत् स्तम्भनम् इति रूपम्। अस्तु, अधुना सूत्रार्थः कः? उच्यते उदः परयोः स्था तथा स्तम्भोः पूर्वसवर्णः भवति। उद इति शब्दात् यदि स्था परे वर्तते चेत् तत्र पूर्वसवर्णः कर्तव्यः। उद इति शब्दात् यदि स्तम्भनम् इति शब्दः भवति चेत् पूर्वसवर्णः कर्तव्यः। अधुना प्रश्नः भवति। प्रश्नः कः? स्था इत्यत्र सकार अपि अस्ति, थकार अपि अस्ति, स्तम्भ इत्यत्र अपि तादृश एव स्थितिः चेत् सकारस्य पूर्वसवर्णः इति कर्तव्यः। उत स्था इति सम्पूर्णस्य सकारस्य कर्तव्यः, उत स्तम्भनम् इत्यस्य कर्तव्यः इति एकः प्रश्नः। अपरः प्रश्नः कः? यदि सकारस्य कर्तव्यः पूर्वसवर्ण चेत् सकारस्य पूर्वसवर्णी कः भवति इति अपरः प्रश्नः। अस्तु, प्रश्नः अवगतः। मुख्यत्वेन इदं एतं प्रश्नम् अवगच्छन्तु। उद् इत्यस्मात् अग्रे यदि स्था वर्तते चेत् तत्र आदेः परस्य इति परिभाषा अस्माभिः पूर्वमेव पठिता। आदेः परस्य परिभाषा किं वर्तते? आदिवर्णः यः तस्य पूर्वसवर्णः कर्तव्यः। अस्तु, अत्र सकारस्य पूर्वसवर्णः प्राप्तः। सकारस्य पूर्वसवर्णी कः भवति? तस्य सवर्णः वर्णः कः इति प्रश्नः। सकारस्य स्थानं किं? स्मर्यते केनचित्? नृतुलसानां दन्ताः। ऋतुलसानां दन्ताः इति दन्त्यस्थानं वर्तते तस्य। अस्तु, तथा ऋतुलसानां दन्ताः एते सर्वेपि स्थानिवर्णाः भवन्ति। लृ इति तस्य सवर्णी, तु इति कथनेन त थ द ध न। अधुना सकारस्य स्थाने यदि सवर्ण आदेशः कर्तव्यः चेत् एते सर्वे तु न कर्तुं शक्नुमः। इति कृत्वा यत्र यत्र सवर्ण आदेशः क्रियते तत्र तत्र किं किं द्रष्टव्यं? स्थानं, प्रयत्नश्च। अधुना प्रयत्न सकारस्य कः वर्तते? स्मर्यते वा? यदि न स्मर्यते चेत् तत्र पेज नंबर वर्तते, तत्र चार्ट् एव वर्तते खलु, इदं दृश्यते वा? अत्र वर्तते, संज्ञाप्रकरणे वर्तते। पश्यन्तु, संज्ञाप्रकरणे सकारस्य किं किं
बाह्यप्रयत्नः तद् द्रष्टव्यं। दर्शयामि वा लघुसिद्धान्तकौमुद्यां? दर्शयामि, सर्वेषां कृते उपयोगाय भविष्यति। निमेषमेकम्। दृश्यते खलु? अत्र पश्यन्तु, अत्र आभ्यन्तरप्रयत्न तथा बाह्यप्रयत्नविषये अत्र उच्यते। सकारस्य आभ्यन्तरप्रयत्नः कः इति आभ्यन्तरप्रयत्नाः पञ्चशाः भवन्ति। स्पृष्टः, ईषत्स्पृष्टः, ईषद्विवृत्तः, विवृत्तस्वर संवृत्त इति। अत्र सकारः कस्मिन् प्रयत्ने आगच्छति इति चेत् ईषद्विवृत्त। समीचीनं। ततः अस्य बाह्यप्रयत्नः कः सः ज्ञातव्यः। सकारः कुत्र अस्ति? श ष स इत्यत्र अस्ति। तस्य बाह्यप्रयत्नः कः इति चेत् महाप्राणः, विवारः, श्वासः, अघोषः, एते सर्वेपि तस्य बाह्यप्रयत्नाः। अधुना तवर्गे तादृक् वर्णम् अन्विष्यामः यस्य महाप्राणः, बाह्यप्रयत्नः महाप्राणः वर्तते, विवारः वर्तते, श्वासः वर्तते, अघोषः वर्तते। अधुना तवर्गः कुत्र वर्तते? त थ द ध न अत्र वर्तते। त थ द ध न। अधुना त इत्यस्य बाह्यप्रयत्नः कः? अल्पप्राणः, विवारः, श्वासः, अघोषः। विवारः, श्वास, अघोष इति तु मैच भवति, किन्तु सः अल्पप्राणीयवर्णः इति कृत्वा तं त्यजामः। थकारः अस्ति वा? थकारे महाप्राणः वर्तते, विवारः वर्तते, श्वासः वर्तते, अघोषः वर्तते इति कृत्वा थकारः अपि आगन्तुं शक्नोति। नाम आगच्छति एव, सः एव अन्ते गत्वा सः एव भविष्यति। दकारः अस्ति वा? न। दकारस्य अल्पप्राणः वर्तते, संवारः, नादघोष इति कृत्वा तं त्यजामः। नकारमपि त्यजामः, तस्य अपि समानं। किन्तु धकारः भवति वा? धकारस्य महाप्राणः अस्ति, किन्तु अधुना संवारः, नादः, घोषाः तथा अस्माकं कृते आवश्यकः कः? महाप्राणः आवश्यकः। अस्य महाप्राणः अस्ति, किन्तु सकारस्य विवारः, श्वासः, अघोषः वर्तते, अस्य तु संवारः, नादः, घोषः इति वर्तते। इति कृत्वा धकारः अपि न भवति चेत् एकमेव अवशिष्टः। कः सः? थ इति अवशिष्टः। एतत् पश्यन्तु, अनन्तरं कक्षायाः अनन्तरं सम्यक्तया पश्यन्तु। अस्तु, पुनः विषयं प्रति आगच्छामि। अत्र किं सकारस्य सवर्णिकः इति चेत् अधुना पश्यन्तु, अत्र पुनः तदेव दर्श्यते। अस्य उच्चारणस्थानं दन्तः इति वर्तते। लृतुलसानां दन्ताः। सकारस्य दन्ते इति स्थानं त थ द ध तथा न। त थ द ध इत्यस्य अपि इत्येषामपि दन्त्यस्थानम् अस्ति। दन्त्याः सर्वेपि वर्णाः। नकारस्य दन्त्यः इति अपि स्थानं, नासिका अपि स्थानम्। अस्तु, अधुना एते सर्वे तु सकारस्य स्थाने न भविष्यन्ति, बहवः सन्ति। इति कृत्वा किञ्चित् आभ्यन्तरप्रयत्नविषये पश्यामः। यदा उच्चारणस्थानेन कार्यं न प्रचलति तदा प्रयत्नं प्रति गच्छामः। प्रयत्ने अपि प्रयत्नः द्विधा, आभ्यन्तरप्रयत्नः, बाह्यप्रयत्नः। सकारस्य आभ्यन्तरप्रयत्नः कः इति चेत् ईषद् विवृत्तः वर्तते,
किन्तु एतेषां सर्वेषामपि प्रयत्नः कः? स्पृष्टप्रयत्नः। वर्गीयवर्णानां सर्वदैव स्पृष्टप्रयत्नः भवति। तथ ददन तवर्गः अस्ति इति कृत्वा तेषां स्पृष्टप्रयत्नः। अधुना स्पृष्टप्रयत्न आभ्यन्तरप्रयत्नः अपि म्याच् न भवति इति कृत्वा यदा आभ्यन्तरप्रयत्नेन उच्चारणस्थानेन कार्यं न प्रचलति तदा अन्ते गत्वा बाह्यप्रयत्नं प्रति गच्छामः। अधुना सकारस्य बाह्यप्रयत्नः कः? विहारः, श्वासः, अघोषः तथा महाप्राणः। तथा तकारस्य, थकारस्य, दकारस्य, धकारस्य कस्य तत्र समत्वं वर्तते तद् द्रष्टव्यं। तुल्यता कुत्र चेत् तकारस्य नास्ति, यतोहि तत्र विवारः, श्वासः, घोषः, अघोषः वर्तते, किन्तु अल्पप्राणः इति कृत्वा तत्र म्याच् न भवति। तथैव दकारस्यापि न, धकारस्यापि न, केवल थकारस्य एव तत्र मैचिंग अस्ति इति कृत्वा सकारस्य स्थाने आदेशरूपेण कः भविष्यति? थकारः। अस्तु, पुनः अधुना परिभाषासूत्राणि तैः प्रदीयन्ते। तेषां विषये परिभाषा विषये दृष्ट्वा अग्रे सरामः। तस्मात् इति उत्तरस्य यदा यदा सूत्रे पंचमी विभक्ति, तस्मात् इत्यस्य कः अर्थः? पंचमी निर्देशः। पंचमी निर्देशेन किमपि कार्यं यदि विधीयते, क्रियते चेत् तत् कार्यं वर्णान्तरेण अव्यवहितस्य परस्य ज्ञेयं। वस्तुतः उदाहरणं किम् अस्ति? उत् प्लस् स्थानं। सूत्रे किम् उक्तमासीत्? उदः। उदः इति पंचमी विभक्त्यन्तं पदम्। उत् उपसर्गात् इति अर्थः कर्तुं शक्यते। उत् उपसर्गात् अथवा उत् इति निपातात् इति अर्थः कर्तुं शक्यते। पंचमी निर्देशेन क्रियमाणं कार्यं वर्तते उदस्थः स्तम्भो पूर्वस्य इति सूत्रेण। तत् कार्यं वर्णान्तरेण अव्यवहितस्य परस्य ज्ञेयम्। अधुना तत्र द तथा स इत्यत्र कस्यापि वर्णस्य व्यवधानं नास्ति, अव्यवधानम् अस्ति। अव्यवहितं नास्ति, अव्यवहितम् अस्ति। व्यवधान तथा व्यवहित शब्द समानार्थकः। अधुना तस्य अव्यवहितस्य परस्य कार्यं ज्ञेयम् इति उक्तम्। अधुना पश्यन्तु, परस्य कार्यं विहितं, पुनः सम्पूर्णस्य पदस्य तत्र पूर्वसवर्णः प्राप्तः, किन्तु सम्पूर्णस्य कथं भवितुम् अर्हति इति कृत्वा अपरा परिभाषा क्रियते। अपरा परिभाषा वदति आदेः परस्य। पर इति शब्देन सम्पूर्णस्य स्थानम् इति पदस्य पूर्वसवर्णः प्राप्तः आसीत्, अथवा पर इति पदेन स्तम्भनम् इति सम्पूर्णस्य पदस्य पूर्वसवर्णः प्राप्तः आसीत्, किन्तु सम्पूर्णस्य पदस्य कथं भवितुम् अर्हति पूर्वसवर्णः इति प्रश्नश्चेत् तत्र अनियमः आसीत् इति कृत्वा नियमकारिणी अपरा परिभाषा वर्तते। सा परिभाषा, तां परिभाषां वयं पठितवन्तः खलु। यदा अहं चतस्रः परिभाषाः बोधितवान् तदा तत्र मया आदेः परस्य इति उक्तमासीत्। किं तस्य कः अर्थः? परस्य यद् विहितं, परस्य कृते यत् कार्यं विहितं तत् कार्यं तस्य आदेः वर्णस्य बोध्यं। परस्य कृते नाम स्थानम् इत्यत्र यत् कार्यं विहितं तत् पूर्वसवर्ण इति कार्यं परस्य आदि यः वर्णः तस्य कृते भविष्यति इति अर्थः। सरलं वर्तते। नाम किम्? अधुना स्थानम् इत्यत्र विद्यमानः यः सकारः तस्य सकारस्य तस्य सस्य थः इति भवति। अग्रिमाणि सूत्राणि सरलानि वर्तन्ते। तस्मात् इति उत्तरस्य इति परिभाषया किम् उच्यते? पंचमी निर्देशेन यत् क्रियमाणं कार्यं वर्तते खलु तत् परस्य कृते बोध्यं, परस्य ज्ञेयं। नाम परे सम्पूर्णपदं स्यात्, सम्पूर्णे पदे अपि तत्र कार्यं प्रचलेत् इति तस्य अर्थः। अत्र तु तत् तादृक् उचितं न, इष्टं रूपं तेन न साध्यते इति कृत्वा आदेः परस्य इति अपरा परिभाषा आगच्छति। तया परिभाषया
तत्र किं भवति? परस्य आदिवर्णस्य स्थाने साक्षात् पूर्वसवर्णः आदेशः कर्तव्यः। अधुना सकारस्य आदेशरूपेण अस्माभिः दृष्टः कः? थकारः इति सवर्णी वर्तते इति कृत्वा सकारस्य स्थाने थकारः भवति। तेन किम्? उद् सकारस्य स्थाने थकारः आगच्छति। एतादृक् स्थितिः वर्तते। अधुना एतादृशी स्थितिः वर्तते। उद् थ थानम्। एतावता स्पष्टमस्ति चेत् अग्रे सरामि। अग्रे किम्? एकं नूतनं सूत्रं झरो झरि सवर्णे इति सूत्रं। झर् प्रत्याहारे किं किम् आगच्छति? के वर्णाः आगच्छन्ति? वदन्तु, भवन्तः अपि वदन्तः भवन्तु। झकार आरभ्य झकार So, Jhar will be the first in Varga Prathama, Dvitiya, Tritiya, Chaturtha, and Sa Sha. करेक्ट। इति सर्वेपि वर्गाणां चतुर्थः, वर्गाणां तृतीयः, वर्गाणां द्वितीयः प्रथमः तथा स इति सर्वेपि तत्र सम्मिलिताः भवन्ति। नाम अधुना सूत्रस्य अर्थः पश्यन्तु। हलः परस्य झरः वा लोपः। वस्तुतः अनेन सूत्रेण लोपः क्रियते, किन्तु विकल्पेन लोपः क्रियते। कदा क्रियते? सवर्णे झरि। सवर्ण झर यदि परिवर्तते चेत् तत्र झरः लोपः क्रियते। किन्तु तत्र किं किम् आवश्यकं? तत्र झल् प्रत्याहारस्थ कश्चन वर्णः स्यात्, तस्य परः झर् प्रत्याहारस्थ कश्चन वर्णः स्यात्, झर् प्रत्याहारस्य अग्रे अपि अपरः सवर्ण झर् स्यात्। उदाहरणेन स्पष्टं भविष्यति। किन्तु अस्मिन् सूत्रे अनुवृत्ति कथम् आगता तस्य कृते किञ्चित् अष्टाध्यायीक्रमं पुनः अत्र नावश्यकः वा? नास्ति। वस्तुतः सवर्णे तत् सवर्ण इति पदम् अनुवर्तते तावदेव विशिष्टम्। अस्तु। हल् इति कथनेन सर्वव्यञ्जनानि, झर् इति कथनेन वर्गाणां चतुर्थः, तृतीयः, द्वितीयः, प्रथमः स इति उच्यते। विकल्पेन वा इति शब्दस्य कः अर्थः? विकल्प इत्यस्य कृते एते सर्वेपि शब्दाः आगमिष्यन्ति। किं? कदाचित् सूत्रे वा इति पदम् उपयुज्यते। उदाहरणार्थं हलः परस्य झरः वा इति। यत्र यत्र वा इति पदम् आगच्छति तत्र तत्र किं ज्ञातव्यं? विकल्पेन। कदाचित् तत्र अन्यतरस्याम् इति अपि शब्दः आगमिष्यति, तेन किं? विकल्पेन इति अर्थः। कदाचित् विभाषा इति अपि पदम् आगच्छति, तस्यापि विकल्पः इति अर्थः। इमे शब्दाः पुनः पुनः आगच्छन्ति। बहुधा वा इति पदम् उपयुज्यते। अत्र वा इति विकल्पार्थी भवति, अथवा इति तस्य अर्थः। अस्तु, सूत्रार्थः कः? हलः परस्य झरः विकल्पेन लोपः भवति। कदा? सवर्णे झरि। पश्यन्तु अत्र उद् प्लस् थ प्लस् स्थानम् इति वर्तते। उद् इत्यत्र दकारः अस्ति। दकारः हल् मध्ये आगच्छति वा? हल् प्रत्याहारे दकारः अस्ति खलु? हाँ। ततः हलः परस्य झर् प्रत्याहारस्थ अस्ति वा थकारः? थकारः झर् प्रत्याहारे अस्ति वा? थ अस्ति। तस्य थकारात् परमपि सवर्ण झर् वर्तते वा? अपरः अत्र थकारः अपि वर्तते। नाम किं? हलः परस्य दकारात् परः झर् प्रत्याहारस्थ थकारः अस्ति। तस्मात् थर् वर्णात् अपि अग्रे झरि इति निमित्तम् अस्ति। अत्र झरि अपि निमित्तं, किन्तु कीदृक् निमित्तं? सवर्णे झरि। अत्र सवर्ण एव झर् वर्तते। थकारस्य सवर्ण
थकारः थकारस्य सवर्णी वर्तते इति कृत्वा अधुना किं भविष्यति, तस्य थकारस्य विकल्पेन लोपः भवति। लोपः क्रियते चेत् उत्थानम् इति अवशिष्यते। उत्थानं, यत्र लोपः न तत्र उत्थानम् इति रूपम्। अधुना तत्र एतादृक् स्थितिः वर्तते। अस्यां स्थितौ अपि तत्र किं भवति तद्विषये किञ्चित् पश्यामः। इदं वस्तुतः पूर्वमेव बोधनीयमासीत् खलु। सूत्रार्थः कथं कृतः इति चेत् झयोहोन्यतरस्याम् इत्यस्मात् अन्यतरस्याम् इति पदम् अनुवर्तते, तस्य एव अर्थः वा इति क्रियते। हलो यमां यमि लोपः इति अपरं सूत्रं तत्र भवति। ततः हलः इति पदम् अत्र अनुवर्तते। सूत्रे तु न पुनः पुनः ते न प्रददति अथवा ते न दास्यन्ति, तस्मात् सूत्रं तु लघु भवेत् इति कृत्वा सूत्रार्थकरणवेलायां तत् सौकर्यं भवति। अस्पष्टतार्थं तैः हलः इति स्थापितं। कुतः आगतं हलः इति पदम् इति चेत् हलो यमां यमि लोपः इत्यस्मात् सूत्रात् हल् इति एकं पदम् आगतं, तथा लोपः इति अपि पदं तत्र आगतं। चेत् विकल्पेन इति कुतः आगतम् इति चेत् झयोहोन्यतरस्याम् इत्यस्मात् अन्यतरस्याम् इति पदम् अनुवर्तते। अन्यतरस्याम् इत्यस्य अर्थः वा इति, तावदेव विशिष्टम्। अस्तु, अधुना स्थितिः कीदृक् वर्तते। उत्, वस्तुतः अत्र दकारः स्यात्, तस्य तकारः कथं भवति, तस्य कृते अग्रिमं सूत्रं वर्तते खरीच। अधुना एतत् सूत्रम् आगतं। खरीच इत्यस्य कः अर्थः, अर्थः अस्माभिः दृष्टः। खरी झलां चर स्युः, झलां चरः स्युः, चर्त्वं भवेत्। चर्त्वादेशः अनेन क्रियते, किन्तु निमित्तं किं, खरीच। खरि सति नाम किं, कठोर व्यञ्जनानि यदि परेषु भवन्ति, परे भवन्ति चेत् पदान्त यदि झल् वर्तते, पदान्त स्यात् वा न स्यात्, तस्य किं भवति, चर्त्वं भवति। चर् इत्यनेन किं, वर्गस्य प्रथमाक्षरं भवति। अस्तु, अधुना तेन किं भवति इति, उदः दस्य तः इति भवति। उद् इति उपसर्ग, तस्य दकारः यः अस्ति खलु, तस्य दकारस्य दस्य तः भवति। तः भवति नाम किं, तकारादेशः भवति इति सरलः अर्थः। तेन किं, सर्वप्रथमतया त्रिपाद्याम् अयं क्रमः अनुसर्तव्यः। सर्वदा प्राथम्येन इदं सूत्रं प्रवर्तते। किं, झलां जशोन्ते। तेन किं, वस्तुतः अत्र उत् इति आसीत्, तस्य तकारस्य दकारः क्रियते, जष्ट्वं क्रियते बाय झलां जशोन्ते। अस्तु, दकारः अभूत्। तदनन्तरं किं, तदनन्तरं तस्य दकारस्य तकारः क्रियते। कदा, यदि तस्य पुरतः यदि खर् प्रत्याहारस्थ कश्चन वर्णः भवति चेत् चर्त्वम् अनेन खरीचय अनेन सूत्रेण कृतम्। अग्रे किम्, उत्थानम् इत्यत्र थकारादेशः कृतः। सः केन सूत्रेण, उदस्थास्तम्भो पूर्वस्य इति सूत्रेण तत्र थकारादेशः आगतः। अस्तु, ततः किं, तस्य लोपः भवति विकल्पेन। झरो झरि सवर्णे इत्यनेन एकस्य थकारस्य विकल्पेन लोपः। चेत् उत्थानम् इति लोपपक्षरूपम्, उत्थानम् इति लोपाभावपक्षे, लोपस्य यत्र अभावः तत्र उत्थानम् इति रूपं भवति। अयमेव क्रमः अनुसर्तव्यः। कः क्रमः, जष्ट्वं, जष्ट्वानन्तरं चर्त्वं, चर्त्वानन्तरम् अनन्तरं यदि एतादृक् स्थितिः वर्तते, सर्वं मैच् भवति चेत् इमानि सूत्राणि कर्तव्यानि। कस्मात् अयं क्रमः, अयं क्रमः त्रिपाद्यां सूत्रसङ्ख्याक्रमेण एव सूत्राणां प्रवृत्तिर्भवति इति अर्थः। नाम किं, वस्तुतः लघुसिद्धान्तकौमुदौ खरीच इति सूत्रम् अनन्तरं दत्तं। वस्तुतः तत्र तु क्रमः न अनुस्रियते, तत्र तु प्रक्रियाग्रन्थः वर्तते लघुसिद्धान्तः।
किन्तु अष्टाध्याय्यां क्रमेण सूत्राणां प्रवृत्तिर्भवति। यदि क्रमे पश्यामः चेत् खरीच इत्यस्य सूत्रसङ्ख्या वर्तते, क्षम्यतां तत्र उपरि तु मया भिन्ना लिखिता, खरीच 55 रैट्। अत्र अरे अत्र मया प्रमादेन अभूत्। 55 इति सूत्रक्रमाङ्कः। 55 तदनन्तरं 61 तदनन्तरं 65 इति क्रमेण एव तत्र सूत्राणां प्रवृत्तिः भवति। तेन उत्थानम् उत्थम्बनम् इत्यादिकं रूपाणि कर्तव्यानि। अत्रापि तथैव। एतत् स्पष्टम्? एतत् सर्वं स्पष्टम्। अधुना अपरम् उदाहरणम् आसीत्, तस्मिन् तद् विषये अहं वदामि। उद् प्लस् स्तम्भनं क्षम्यतां, तस्य दकारः कृतः, तकारस्य दकारः कृतः जष्ट्वं झलां जषन्ति इति सूत्रेण। तेन एव क्रमेण दकारस्य अधुना तकारः क्रियते खरि परे सति, खरि च इति सूत्रेण चर्त्वं, ततः पुनः अस्य तकारादेशः अभूत्। ततः अनन्तरं क्रमेण किं सूत्रं भविष्यति, भवन्तः स्मरन्ति एव, उदः स्थास्तम्भो पूर्वस्य। तेन किम्, अस्य सकारस्य थकारः भवति अनेन सूत्रेण। अस्तु, थकारः कृतः, ततः किं, ततः अग्रिमं सूत्रं वर्तते झरो झरि सवर्णे। यदि सवर्ण झर् परे वर्तते चेत् प्रिवियस् यः झर् तस्य वर्णस्य विकल्पेन लोपः, चेत् अधुना किं, त इति वर्णस्य थ इति वर्णस्य लोपः क्रियते, क्षम्यतां, थकारस्य लोपः क्रियते चेत् किम् अवशिष्यते, उत्तम्भनम् इति अवशिष्यते। यत्र लोपः नास्ति तत्र एतादृक् स्थितिः उत्थम्भनम् इति स्थितिः, विकल्पेन रूपद्वयम्। इदं स्पष्टम्? यदि प्रश्नः अस्ति, अत्रापि क्रमः सः एव, इदं मया लिखितं त्रिपाद्यां सूत्रसङ्ख्या क्रमेण एव सूत्राणां प्रवृत्तिः इति ज्ञातव्यं। प्रथमतया जष्ट्वं, ततः खरि च नाम चर्त्वं, ततः यदि आवश्यकं सर्वं कार्यं तेन क्रमेण कर्तव्यम्। अस्तु, एतत् स्पष्टम्? अधुना अग्रिमः सन्धिप्रकारः वर्तते। अग्रिमः सन्धिप्रकारः अपि पूर्वसवर्णः एव। सूत्रं वर्तते झयोहोन्यतरस्यां। सूत्रार्थः कः? झयः परस्य हस्य वा पूर्वसवर्णः। अयमपि समानमेव, अत्रापि समानमेव भवति कार्यं। पूर्वत्र सिद्धं संहितायाम् इत्येषां तत्र किं भवति, अधिकारः भवति। अनुस्वारस्य यै परसवर्ण इत्यस्मात् सूत्रात् सवर्णः इति पदम् अत्रापि अनुवर्तते। उदस्थास्तम्भो पूर्वस्य इत्यस्मात् सूत्रात् पूर्वस्य इति पदम् अत्र अनुवर्तते, तेन पूर्वसवर्णः इति अर्थः क्रियते। ततः इदं सूत्रं किं वदति, झयो होन्यतरस्याम् इति उच्यते। झयः हकारः अन्यतरस्यां, हकारस्य अन्यतरस्यां नाम किं, झयः परस्य यः हकारः वर्तते तस्य हकारः विकल्पेन पूर्वसवर्णी भवति इति अर्थः। अधुना हकारस्य स्थानं किम्? हकारस्य स्थानं कंठ। कंठ, कंठ इति कंठस्थानीयवर्णः, तस्य कंठ इति स्थानम्। अस्तु, अधुना कंठे अपरे अपि विद्यमानाः वर्णाः भवन्ति। अकुह, कवर्गः। कवर्गे तादृक् वर्णः अन्वेष्टव्यः यस्य नाद घोष
संहारः महाप्राणः वर्तते। अधुना तस्मिन् विषये अहं स्लैड् दर्शयामि, पश्यन्तु। उच्चारणस्थानं हकारस्य वर्तते कण्ठ। तत्र क ख ग घ ङ इत्यत्र कण्ठस्थानीय इमे सर्वेपि वर्णाः भवन्ति। ङ इत्यस्य कण्ठापि स्थानं नासिकापि स्थानम् इति कृत्वा गकारं त्यजामः। इमे सर्वे आदेशाः न भवितुमर्हति एकस्मिन्नेव प्रदेशे हकारे इति कृत्वा अभ्यन्तरप्रयत्न। हकारस्य अभ्यन्तरप्रयत्न ईषद्विवृत्तः, एतेषां तु स्पृष्टः वर्गीयवर्णाः इति कृत्वा स्पृष्टप्रयत्न इति कृत्वा अभ्यन्तरप्रयत्न म्याच् न भवति। अतः अग्रिमः प्रकारः बाह्यप्रयत्न। बाह्यप्रयत्ने संवारः, नादः, घोषः, महाप्राणः इति हकारस्य वर्तते। तादृक् कवर्गे कः? ककारः नास्ति, ककारस्य तु अल्पप्राणः वर्तते इति कृत्वा सः त्यज्यते। अतः संवारनाद इत्यादिकमपि म्याच् न भवति। हकारस्यापि म्याच् न भवति, यद्यपि सः महाप्राणः किन्तु विवारः, श्वासः, अघोषः। गकारस्य किं? संवारनादघोषः अस्ति किन्तु अल्पप्राणः इति कृत्वा सः अपि न भवितुमर्हति। अधुना अवशिष्यते घकारः। घकारस्य संवारः अपि अस्ति, अयमपि संवारः, नादः अपि अस्ति, अत्रापि नादः, घोषः घोषः, महाप्राणः महाप्राणः। अधुना हकारस्य स्थाने यदि कुत्रापि सवर्णी आदेशः क्रियते चेत् सः घकार एव भविष्यति इति ज्ञातव्यं। तेन किं? पश्यन्तु, वाग् प्लस् हरि इति उदाहरणं। तत्र हकारस्य वाग् इत्यत्र गकारः झय प्रत्याहारे आगच्छति वा? आगच्छति। झय इति प्रत्याहारे कपये इति यावत् चतुर्थः, द्वितीयः, तृतीयः, प्रथमः वर्गस्य वर्णाः भवन्ति। गकारः तत्र आगच्छति। हकारः वर्तते, तस्य अनन्तरं हकार इत्यस्य यदि विभक्तिं पश्यामः, हः हस्य इति तस्य अर्थः। नाम किं? षष्ठी विभक्ति वर्तते। षष्ठी विभक्ति यदि सूत्रे आगच्छति तस्य अर्थः कः? स्थानी। तस्मिन् स्थानौ आदेशरूपेण कः विधीयते? घकारः। पूर्वसवर्णः इति प्रथमान्तं। पूर्वसवर्ण इति प्रथमान्तं। प्रथमान्तः आदेशपूर्वसवर्ण इत्यनेन घकारस्य ग्रहणमेव कर्तव्यम्, अन्येषां न। तेन किं? वाग् घ हरि। वस्तुतः हरि इति शब्दः, किन्तु हकारं तत्र सेपरेट् कृतं। हकारस्य स्थाने घकारः। वाग्घरि इति एकं रूपं। यत्र पूर्वसवर्णः न भवति तत्र रूपं तथैव अवशिष्यते, वाग् हरि इति। एतत् सर्वं भवन्तः जानन्ति एव। झय इति पञ्चम्यन्तं, हकार इति षष्ठ्यन्तं पदं, तत्र पूर्वसवर्णः आदेशरूपेण विधीयते, प्रथमान्तं पदं, तेन वाग्हरि वाग्हरि इति रूपं। तथैव अपराणि उदाहरणानि षट् अधिक हयाः। हयाः नाम अश्वाः। तत्र हकारस्य स्थाने सवर्ण आदेशः क्रियते चेत् ढकारः इति सवर्णी भवति। ट ठ ड ढ नाम वर्गस्य चतुर्थः। तथैव अच् हलौ, तत्र अज्झलौ, हल् इत्यस्य झकारः।